अथैकादशः सर्गः। रामस्य वचनम् श्रुत्वा हर्षपौरुषवर्धनम् सुग्रीवः पूजयाञ्चक्रे राघवम् प्रशशंस च असंशयम् प्रज्वलितैस्तीक्ष्णैर्मर्मातिगैः शरैः त्वम् दहेः कुपितो लोकान् युगान्त इव भास्करः वालिनः पौरुषम् यत्तद्यच्च वीर्यम् धृतिश्चया तन्ममैकमनाः श्रुत्वा विधत्स्व यदनन्तरम् समुद्रात् पश्चिमात् पूर्वम् दक्षिणादपि चोत्तरम् क्रामत्यनुदिते सूर्ये वाली व्यपगतक्लमः अग्राण्यारुह्य शैलानाम् शिखराणि महान्त्यपि ऊर्ध्वमुत्पात्य तरसा प्रतिगृह्णाति वीर्यवान् बहवः सारवन्तश्च वनेषु विविधाद्रुमाः वालिना तरसा भग्ना बलम् प्रथयतात्मनः महिषो दुन्दुभिर्नाम कैलासशिखरप्रभः बलम् नागसहस्रस्य धारयामास वीर्यवान् स वीर्योत्सेकदुष्टात्मा वरदानेन मोहितः जगामस महाकायः समुद्रम् सरिताम् पतिम् ऊर्म्यमन्तमतिक्रम्य सागरम् रत्नसञ्चयम् मम युद्धम् प्रयच्छेति तमुवाच महार्णवम् ततः समुद्रो धर्मात्मा समुत्थाय महाबलः अब्रवीद्वचनम् राजन्नसुरम् कालचोदितम् समर्थो नास्मि ते दातुम् युद्धम् युद्धविशारदा श्रूयताम् त्वभिधास्यामि यस्ते युद्धम् प्रदास्यति शैलराजो महारण्ये तपस्वि शरणम् परम् शङ्करश्वशुरो नाम्ना हिमवानिति विश्रुतः महाप्रस्रवणोपेतो बहुकन्दरनिर्झरः स समर्थस्तव प्रीतिमतुलाम् कर्तुमर्हति तम् भीतमिति विज्ञाय समुद्रमसुरोत्तमः हिमवद्वनमागम्य शरश्चापादिवच्युतः ततस्तस्य गिरेः श्वेता गजेन्द्रप्रतिमाः शिलाः चिक्षेप बहुधा भूमौ दुन्दुभिर्विननाद च ततः श्वेताम्बुदाकारः सौम्यः प्रीतिकराकृतिः हिमवानब्रवीद्वाक्यम् स्व एव शिखरे स्थितः क्लेष्टुमर्हसि माम् न त्वम् दुन्दुभे धर्मवत्सला रणकर्म स्वकुशलस्तपस्वि शरणो ह्यहम् तस्य तद्वचनम् श्रुत्वा गिरिराजस्य धीमतः उवाच दुन्दुभिर्वाक्यम् क्रोधात् संरक्तलोचनः यदि युद्धे समर्थस्त्वम् मद्भयाद्वाणिरुद्यमः तमाचक्ष्वप्रदद्यान्मे यो हि युद्धम् युयुत्सतः हिमवानब्रवीद्वाक्यम् श्रुत्वा वाक्यविशारदः अनुक्तपूर्वम् धर्मात्मा क्रोधात् तमसुरोत्तमम् वाली नाम महाप्राज्ञशक्रपुत्रः प्रतापवान् अध्यास्ते वानरः श्रीमान् किष्किन्धामतुलप्रभा स समर्थो महाप्राज्ञस्तव युद्धविशारदः द्वन्द्वयुद्धम् स दातुम् ते नमुचेरिव वासवः तम् शीघ्रमभिगच्छत्वम् यदि युद्धमिहेच्छसि स हि दुर्मर्षणो नित्यम् शूरः समरकर्मणि श्रुत्वा हिमवतो वाक्यम् कोपाविष्टः स दुन्दुभिः जगामताम् पुरीम् तस्य किष्किन्धाम् वालिनस्तदा धारयन्माहिषम् रूपम् तीक्ष्णशृङ्गो भयावहः प्रावृषीव महामेघस्तोयपूर्णो नभस्थले ततस्तुद्वारमागम्य किष्किन्धाया महाबलः ननर्दकम्पयन् भूमिम् दुन्दुभिर्दुन्दुभिर्यथा समीपजान्द्रुमान् भञ्जन् वसुधाम् दारयन् खुरैः विषाणेनोल्लिखन् दर्पात् तद्वारम् द्विरदो यथा अन्तःपुरगतो वाली श्रुत्वा शब्दममर्षणः निष्पपातसहस्त्रीभिस्ताराभिरिव चन्द्रमाः मितम् व्यक्ताक्षरपदम् तमुवाच स दुन्दुभिम् हरीणामीश्वरो वाली सर्वेषाम् वनचारिणाम् किमर्थम् नगरद्वारमिदम् रुद्ध्वा विनर्दसे दुन्दुभे विदितो मेऽसि रक्ष प्राणान् महाबला तस्य तद्वचनम् श्रुत्वा वानरेन्द्रस्य धीमतः उवाच दुन्दुभिर्वाक्यम् क्रोधात् संरक्तलोचनः न त्वम् स्त्रीसन्निधौ वीरवचनम् वक्तुमर्हसि
मम युद्धम् प्रयच्छाद्य ततो ज्ञास्यामि ते बलम् अथवा धारयिष्यामि क्रोधमद्य निशामि माम् गृह्यतामुदयस्वैरम् कामभोगेषु वानरा दीयताम् सम्प्रदानम् च परिष्वज्य च वानरान् सर्वशाखामृगेन्द्रस्त्वम् संसादय सुहृज्जनम् सुदृष्टाम् कुरु किष्किन्धाम् कुरुष्वात्मसमम् पुरे क्रीडस्व च समम् स्त्रीभिरहम् ते दर्पशासनः यो हि मत्तम् प्रमत्तम् वा भग्नम् वा रहितम् कृशम् हन्यात् सभ्रूणः लोके त्वद्विधम् मदमोहितम् सप्रहस्याब्रवीन्मन्दम् क्रोधात्तमसुरेश्वरम् विसृज्यता स्त्रियः सर्वास्तारा प्रभृतिकास्तदा मत्तोऽयमिति मामंस्था यद्यभीतोऽसि संयुगे मदोऽयम् सम्प्रहारेऽस्मिन् वीरपानम् समर्थ्यता तमेव मुक्त्वा सङ्क्रुद्धो मालामुत्क्षिप्य काञ्चनीम् पित्रा दत्ताम् महेन्द्रेण युद्धाय व्यवतिष्ठता विषाणयोर्गृहीत्वा तम् दुन्दुभिम् गिरिसन्निभम् आविध्यत तथा वाली विनदन् कपिकुञ्जरः बलाद्यापादयाञ्चक्रेण नर्द च महास्वनम् श्रोत्राभ्यामथ रक्तम् तु तस्य शुश्रावपात्यतः तयोस्तु क्रोधसम्रम्भात् परस्परजयैषिणोः युद्धम् समभवद्घोरम् दुन्दुभेर्वालिनस्तथा अयोध्यत तदा वाली शक्रतुल्यपराक्रमः मुष्टिभिर्जानुभिः पद्भिः शिलाभिः पादपैस्तथा परस्परम् घतोस्तत्र वानरासुरयोस्तदा आसीद्धीनोऽसुरो युद्धे शक्रसूनुर्व्यवर्धत तम् तु दुन्दुभिमुद्यम्य धरण्यामभ्यपातयत् युद्धे प्राणहरे तस्मिन्निष्पिष्टो दुन्दुभिस्तदा स्रोतोभ्यो बहुरक्तम् तु तस्य शुश्रावपात्यतः पपात च महाबाहुः क्षितौ पञ्चत्वमागतः तम् तोलयित्वा बाहुभ्याम् गतसत्त्वमचेतनम् चक्षेपवेगवान् वाली वेगेनैकेन योजनम् तस्य वेगप्रविद्धस्य वक्त्राक्षत च बिन्दवः प्रपेतुर्मारुतोत्क्षिप्ता मतङ्गस्याश्रमम् प्रति तान् दृष्ट्वा पतितांस्तत्र मुनिः शोणितविप्रुषः क्रुद्धस्तस्य महाभागचिन्तयामास कोऽन्वयम् येनाहम् सहसा स्पृष्टः शोणितेन दुरात्मना कोऽयम् दुरात्मा दुर्बुद्धिरकृतात्मा च बालिशः इत्युक्त्वा स विनिष्क्रम्य ददृशे मुनिसत्तमः महिषम् पर्वताकारम् गतासुम् पतितम् भुवि स तु विज्ञाय तपसा वानरेण कृतम् हि तत् उत्ससर्ज महाशापम् क्षेप्तारम् वानरम् प्रति इह तेनाप्रवेष्टव्यम् प्रविष्टस्य वधो भवेत् वनम् मत्संश्रयम् येन दूषितम् रुधिरस्रवैः क्षिपदापादपाश्चेमे सम्भग्नाश्चासुरीम् तनूम् समन्तादाश्रमम् पूर्णम् योजनम् मामकम् यदि आगमिष्यति दुर्बुद्धिर्व्यक्तम् स न भविष्यति ये चास्य सचिवाः केचित् संश्रिता मामकम् वनम् न च तैरिह वस्तव्यम् श्रुत्वा यान्तु यथा सुखम् तेऽपि वा यदि तिष्ठन्ति शपिष्येतानपि ध्रुवम् वनेऽस्मिन्मामके नित्यम् पुत्रवत्परिरक्षिते पत्राङ्कुरविनाशाय फलमूलाभवाय च दिवसश्चाद्य मर्यादायम् द्रष्टाश्वोऽस्मि वानरम् बहुवर्षसहस्राणि स वै शैलो भविष्यति ततस्ते वानराः श्रुत्वा गिरम् मुनिसमीरिता निश्चक्रमुर्वनात् तस्मात् तान् दृष्ट्वा वालिरब्रवीत् किम् भवन्तः समस्ताश्च मतङ्गवनवासिनः मत्समीपमनुप्राप्ता अपि स्वस्ति वनौकसा ततस्ते कारणम् सर्वम् तथा शापम् च वालिनः शशंसुर्वानराः सर्वे वालिने हेमपालिते एतच्छ्रुत्वा तदा वाली वचनम् वानरेरितम् समहर्षम् समासाद्य याचते स्म कृताञ्जलिः महर्षिस्तमनादृत्य प्रविवेशाश्रमम् प्रति शापधारणभीतस्तु वाली विह्वलताम् गतः ततः शापभयाद्भीतो ऋष्यमूकम् महागिरिम्
प्रवेष्टुम् नेच्छति हरिर्द्रष्टुम् वापि नरेश्वर तस्या प्रवेशम् ज्ञात्वाहमिदम् राममहावनम् विचरामि सहामात्योर्विषादेन विवर्जितः एषोऽस्थि निचयस्तस्य दुन्दुभेः सम्प्रकाशते वीर्योत्सेकान्निरस्तस्य गिरिकूटनिभो महान् इमे च विपुलाः सालाः सप्तशाखावलम्बिनः यत्रैकम् घटते वाली निष्पत्रयितुमोजसा एतदस्या समम् वीर्यम् मया राम प्रकाशितम् कथम् तम् वालिनम् हन्तुम् समरे शक्ष्यसे नृप तथा ब्रुवाणम् सुग्रीवम् प्रहसन् लक्ष्मणो ब्रवीत् कस्मिन् कर्मणि निर्वृत्ते श्रद्धया वालिनो वधम् तमुवाचाथ सुग्रीवः सप्तसालानि मान् पुरा एवमेकैकशो वाली विव्याथाथ स चासकृत् रामो निर्दारयेदेषाम् बाणेनैकेन च द्रुमम् वालिनम् निहतम् मन्ये दृष्ट्वा रामस्य विक्रमम् हतस्य महिषस्यास्थिपादेनैकेन लक्ष्मण उद्यम्य प्रक्षिपेच्चापि तरसा द्वे धनुष्यते एवमुक्ता तु सुग्रीवो रामम् रक्तान्तलोचनम् ध्यात्वा मुहूर्तम् काकुत्स्थम् पुनरेव वचोऽब्रवीत् शूरश्च शूरमानी च प्रख्यातबलपौरुषः बलवान् वानरो वाली संयुगेष्वपराजितः दृश्यन्ते चास्य कर्माणि दुष्कराणि सुरैरपि यानि सञ्चिन्त्य भीतोऽहमृष्यमूकमुपाश्रितः तमजय्यमधृश्यम् च वानरेन्द्रममर्षणम् विचिन्तयन्नमुम् चापि ऋष्यमूकममुन्त्वहम् उद्विग्नः शङ्कितश्चाहम् विचरामि महावने अनुरक्तैः सहामात्यैर्हनुमत्प्रमुखैर्वरैः उपलब्धम् च मे श्लाघ्यम् सन्मित्रम् मित्रवत्सल त्वामहम् पुरुषव्याघ्रहिमवन्तमिवाश्रितः किन्तु तस्य बलज्ञोऽहम् दुर्भ्रातुर्बलशालिनः अप्रत्यक्षम् तु मे वीर्यम् समरे तव राघव न खल्वहम् त्वाम् तुलयेनावमन्येन भीषये कर्मभिस्तस्य भीमैश्च कातर्यम् जनितम् मम कामम् राघवते वाणी प्रमाणम् धैर्यमाकृतिः सूचयन्ति परम् तेजो भस्मच्छन्नमिवानलम् तस्य तद्वचनम् श्रुत्वा सुग्रीवस्य महात्मनः स्मितपूर्वमथो रामः प्रत्युवाच हरिम् प्रति यदि न प्रत्ययोऽस्मासु विक्रमे तव वानर प्रत्ययम् समरे श्लाघ्यमहमुत्पादयामि ते एवमुक्त्वा तु सुग्रीवम् सान्त्वयन् लक्ष्मणाग्रजः राघवो दुन्दुभेः कायम् पादाङ्गुष्ठेन लीलया तोलयित्वा महाबाहुश्चिक्षेपदशयोजनम् असुरस्य तनुम् शुष्काम् पादाङ्गुष्ठेन वीर्यवान् क्षिप्तम् दृष्ट्वा ततः कायम् सुग्रीवः पुनरब्रवीत् लक्ष्मणस्याग्रतो रामम् तपन्तमिव भास्करम् हरीणामग्रतो वीरमिदम् वचनमर्थवत् आर्द्रः समांसः प्रत्यग्रः क्षिप्तः कायः पुरा सखे परिश्रान्तेन मत्तेन भ्रात्रा मे वालिना तदा लघुः सम्प्रति निर्मांसस्तृणभूतश्च राघव क्षिप्त एवम् प्रहर्षेण भवता रघुनन्दन नात्र शक्यम् बलम् ज्ञातुम् तव वातस्य वाधिकम् आर्द्रम् शुष्कमिति ह्येतत् सुमहद्राघवान्तरम् स एव संशयस्तात तव तस्य च यद्बलम् सालमेकम् विनिर्भिद्य भवेद्व्यक्तिर्बलाबले कृत्वैतत्कार्मुकम् सज्यम् हस्तिहस्तमिवाततम् आकर्णपूर्णमायम्य विसृजस्व महाशरम् इमम् हि सालम् प्रहितस्त्वया शरो न संशयोऽत्रास्ति विदारयिष्यति अलम् विमर्शेन मम प्रियम् ध्रुवम् कुरुष्व राजन् प्रतिशापितो मया यथा हि तेजस्वरः सदारविर्यथा हि शैलो हिमवान् महादृशु यथा चतुष्पात्सु च केसरीवरस्तथा नराणामसि विक्रमे वरः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 11 सर्गः।